ॐ श्रीरामचन्द्राय नमः ॐ श्रीराघवं दशरथात्मजमप्रमेयम् सीतापतिं रघुकुलान्वयरत्नदीपम् श्रीराघवं दशरथात्मजमप्रमेयम् सीतापतिं रघुकुलान्वयरत्नदीपम् नुबाहु आजानु अरविन्ददळायताक्षम् आजानुबाहु अरविन्ददळायताक्षम् रामम् निशाचर विनाशकरम् रामं निशाचर विनाशकरम् नमामि ॐ रघुवराय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रप्रचोदयात् ॐ महादेव्यै च विद्महे रामपत्नी च धीमहि तन्नो सीता प्रचोदयात् ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत्प्रचोदयात् ॐ गदाधराय विद्महे रामकृष्णाय धीमहि तन्नो देवप्रचोदयात् ॐ शेषाचलाय विद्महे श्रीनिवासाय धीमहि तन्नो वेङ्कटेशप्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् तन्नो पद्मावती प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् ॐ शान्तिः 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 हरिः ॐ तत्सत् सर्वं श्रीसीतारामचन्द्रार्पणमस्तु श्रीशारदा रामकृष्णार्पणमस्तु श्री वेंकटेश्वरस्वामी अर्पणमस्तु